गणपतिगुम्हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन् नूतिभिः सेदसादनम् ओम् महागणाधिपतये नमः अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्पृच्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीशाम्बसदा शिवप्रसाद सिद्ध्यर्थ्येजपे विनियोगः ओ अग्निहोत्रात्मने अङ्गुष्टाभ्याम् नमः ॐ दर्शपूर्णमासात्मने तज्जनीभ्याम् नमः ॐ चातुर्मास्यात्मने मध्यमाभ्याम् नमः ॐ निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः ॐ ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः ॐ सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वशतु ॐ निरूढपशुबन्धात्मने कवचाय हुं ॐ ज्योतिष्टोमात्मने नेत्रत्रयाय वंशट् ॐ सर्वकृत्वात्मने अस्त्राय भट। ॐ भूर्भुवः सुवरोपितदिग्बन्धः ध्यानम् आपातालनभस्तलान्तभुवन ब्रह्माण्डमा विस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाम् जपेत् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोभिषिञ्चेच्छिवम् ब्रह्माण्डम् व्याप्तदेहाभसित हि मरुजा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दा का कलित शशिकलाश्चण्डकोदण्डहस्ताः रुद्राक्षमाला सुलितवपुषस्याम्भवा मूर्तिभेदाः रुद्राश्री रुद्रसूक्त प्रकटित प्रयच्छन्तु सौख्यम् ्यञ्च मे मयश्च मे प्रियं च मेनुकामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे महस्यश्च मे एषश्च मे भश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे शूश्च मे प्रसूच मे क्षीरं च मे वयश्च मे मृतं च मे यक्ष्वं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मेन मित्रं च मे भयञ्च मे सुगं च मे शयलं च मे श्रोषा च मे सुधिरं च मे ॐ श्याम् धिश्याम् शान्तिः ॐ भगवते रुद्राय नमस्ते रुद्रमन्यमूतो इश वे नमः नमस्ते अस्तुन्वने मुतते नम या तयुषु शिव तमा शिव बभूम देधनु शिवा शव्या या ततया नो रुद्रमृया या ते रुद्रशिवा तनूरघोरा तया नुभाषं तया गिरीशंता चाकशी शिवाम् गिरित्रताम् कुरु माहि पुंसे पुरुषम् जगत् शिवेन वचसात्त्वा गिरिशाच्छा वदामसि यथा नः असत् प्रथमो दैव्यो रिषक् अही सर्वान् सर्वान्यम् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः ये चे रुद्रा अभितो दिक्षु सिताः सहस्रशो वैशागुम्हेणीमहे असौ विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः दृशन्मुदहार्यः उतैनम् विश्वाभूता निस दृष्टो नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानोधुम् तेभ्योऽकरम् नमः प्रमुञ्चधन्वरस्त्वमुभयोरात्रियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वपा अवतत्यधनुस्त्वपुम् सहस्राक्षस शुधे निषेद्य शल्यानाम् मुखा शिवो नः सुमनाभवा विद्यम् धनुः कपर्दिनो विषल्यो बाणवागुम्बुता अनेशन्नस्येषव आभुरस्य निषम् या ते शेतिर्मीढृष्टमहस्ते बभूव ते धनुः तयास्मान् स्वान्निश्वतस्वमयक्ष्मया परिभुजा नमस्ते अस्वायुधाय नातराय धृष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिरे धन्वनो हेतिरस्मान्मृत्तु विश्वतः अहो यैषुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु विश्वेश्वराय महादेवाय त्र्यम्भगाय त्रिपुरान्ध्रकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरञ्जबाहवेशे नान्ये दिशां च पतयेन मो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतयेन नमो नमस्तस्पिञ्जराय द्विषीमते पथीनां पतयेन मो नमो बभ्रुशाय विं व्याधिनेन्नानां पतयेन मो नमो हरिकेशायोपवीरिणे पुष्टानां पत येन मो नमो भवस्य हेत्यै जगतां पतयेन नमो नमो रुद्राय यातताविने तथा पतयेन मो नमः सूताया हन्ताय वनानां पतयेन मो नमो नमो रोहितायस्तपतये वृक्षाणां पतयेन मो नमो मन्त्रिणे वाणिजाय कक्षाणां कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताजौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्रवीताय धाव ते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आ व्याधिनीनां पत नमः ककुभाय निशङ्गिणे स्तेनाम्पत येन मो नमो नि शृङ्गिणुधिमते तस्कराणां पत येन नमो वञ्चते परिवञ्चते स्तायूनां पत येन नमो निचेरवे परिचरायारण्यानां पत नमो मो नमः काविभ्यो जिघागुंसद्भ्योमुष्णतां नमो नमो मद्भ्यो न कञ्चरभ्यः प्रकुण्डानां पत येन मो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पत येन मो नम इषुमद्भ्योऽधन्वादिभ्यश्च भो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमासीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्र भ्यश्च भो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आ व्याधिनेभ्यो विविध्यन्तेभ्यश्च भो नमो नमवगणाभ्यश्चिमतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्स्पतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो, नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महाद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्य भ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नेनाभ्यश्चेनानिभ्यश्च भो नमो नमः क्षत्रुभ्यश्च संग्रहेतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च भो नमो नम इषभ्यो कृभ्यश्च भो नमो नमो मृगयुभ्य स्वदिभ्यश्च वो नमो नमः पदिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलकृवाय च सिदकंठाय च नमक्ख पर्दनेय च युक्तकेशाय च नमस् सहस्रक्षाय च शतधन्वाने च नमो गिरिषाय च सिपिविष्टाय च नमो वीष्टमाय च च नमो अश्वाय च वामनाय च नमो भृगुते च मरीषये च नमो वृद्धाय च समृद्धवने च नमो ्याय च प्रथमाय च नम आशमे चाधिराय च चा, नम शीघ्र्याय च शीभ्याय च नम पूर्व्याय चावन्याय च चा, नम नमश्रोतस्याय च दीप्याय च

य च नमः शूराय चावभिन्दते च नमो बर्मिणे च वरोधने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतशेराय च नमो दुन्दुभ्याय चाहनन्याय नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषण्डिने चेमदे चनमस्तीक्ष्णे अवेचायुधिने चनमस्वायुधाय च सुधन्वने चनमश्रुत्याय चपथ्याय च नमः च च चनमश्रूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय य च भक्त्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेध्याय च विद्युक्त्याय च नम ईद्र्याय चाथव्याय च नमोवात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुमाय च नम सोमा चुद्रा च नमस्ताम्रा चारुणा च नम शा च पशुपत ये चम उग्रा चीवाय च नमो अग्रेवताय वृक्षेभ्यो हरिकेशेभ्यो नमस्ताय नम शंभव च मोभवे च नम शंक चयस्कराय च नम शिवाय शिवतराय ्याय च नमः पायाय चार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आरार्याय चाराध्याय च नमशिष्ट्याय च फेन्याय च नमस्य कत्याय च प्रवाह्याय च न महिण्याय च प्रपथ्याय जनमह्िगंशयाय दक्षयणाय जनमह्कपर्जने च पुलस्तने च न भोगोष्ठ्याय च गृह्याय च नमस्तल्याय जगेह्याय ज नम काट्याय जगपरेष्ठा ज नमो नमो हृदयाय ज निवेश्याय ज नम पाकुंसव्याय ज चो लभ्याय ज च सूर्याय ज नम पन्याय ज पर्णश्याय ज नमोपुरमाणा च प्रख्यते ज वक्किरिकेभ्यो देवानागुङ्लयेभ्यो नमो विक्षिणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमिवत्केभ्यः द्रावे अन्धसस्पथे दरिद्रन्नीललोहिता এসাম পুরুশানা এসাম পশুনা আভের রোমো এসাম কিংচানা মমতো